नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अफ्गानिस्तान् राष्ट्रस्य राजधान्यां काबूल् नगरे वर्तमाने आदुरालये अतीतदिने पाकिस्तान् सैन्येन कृते व्योमाक्रमणे 400-नाम् उपरि जनाः मृताः 300-उपरि जनाः व्रणिताश्च सन्तीति अफ्गान् सर्वकारः पत्रमाध्यमद्वारा न्यवेदयत्। उन्मादकवस्तुषु आसक्तानां कृतेषु प्रवर्तमाने आदुरालये एव आक्रमणम् अजायत। आदुरालयस्य 5 अट्टाः परिपूर्णतया स्खलिताः भवन्ति। तत्र 300-उपरि रोगिणः आसन्। बहवः जनाः छिन्नभिन्नानाम् अट्टानाम् अन्तः एव वर्तन्ते। मरणसङ्ख्याश्च अस्मात् परं बहूनि भविष्यन्ति इति सर्वकारः वदति। पाकिस्तान् राष्ट्रं विरुद्ध्य सुशक्तां सैनिकनिर्णयः करिष्यति इति अफ्गान् सैन्यं न्यवेदयत्। भारतराष्ट्रस्य IT नगरम् इति ख्यातं प्राप्तं नगरं भवति बेङ्गलूर्। नगरे च विप्रो, इन्फोसिस्, TCS प्रभृति प्रधानभारत IT संघाः, गूगल, आमसोन, मैक्रोसॉफ्ट प्रभृति अन्ताराष्ट्र भीमागार IT संघाश्च प्रवर्तन्ते। सॉफ्टवेयर साङ्केतिकविद्याः स्टार्टअप संघाः च तत्र बहुत्वेन सन्ति। अतः एव भारतस्य सिलिकन् वाली इति नाम्ना बेङ्गलूरु देशः विख्यातः अस्ति च। तथापि एषा प्रौढिः ईषत्कालं बेङ्गलूरु नगरं न लभते इति पठनं। बेङ्गलूरु नगरं विरुद्ध्य हैदराबाद् नगरं स्वदेशीय विदेशीय IT संघाः परिगणयन्ति इति वार्ता। वर्तमानकाले च प्रमुख वैद्यकीयनिर्माणसङ्घः लोन्सा संघः हैदराबाद् नगरम् एव चिन्वति स्म। अतीतवर्षे च आगोलसङ्घैः स्थापितेषु 85 केन्द्रेषु 35 केन्द्राणि हैदराबाद् नगरमेव चितमस्ति। एषः निर्णयश्च हैदराबाद् नगरस्य IT मेखलायां प्राधान्यं कल्पयति च। धन्यवादः।